व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य तत्रापि उपसर्गाद्रित धातु इति सूत्रस्य विचारः प्रचलति। उपसर्गाद्रित धातु इति सूत्रे साम्प्रतं यः प्रसङ्गः प्रचलति व्याख्यानाय सः विप्रतिषेधविषये। यत्र पूर्वदिने यणादेशात् गुणः अथ च इरुर्गुणवृद्धिविधयश्च एतद्विषये विचारः अत्र सञ्जातः। यत्र यणविषये दध्यत्र मध्वत्र इति यणादेशस्य मुख्यम् अवकाशं स्वीकृत्य अथ च आद्गुणस्य खट्वेन्द्र खट्टोदकमित्यत्र मुख्यम् अवकाशं स्वीकृत्य वृक्षोत्र प्रक्षोतत्र वृक्ष उ अत्र प्रक्ष उ अत्र इत्यत्र गुणः प्राप्तिर्भवति। एवं यणः प्राप्तिर्भवति सर्वं प्रबाध्य अत्र पूर्वं गुणः अनन्तरम् इङ्गापदिपूर्वरूपे कृते सति एतत् उदाहरणस्य तस्य सिद्धिर्भवति। एवं इर उर गुणवृद्धिविधयः एते अपि तत्र अत्र यणादेशं प्रबाध्य भवन्ति इति अत्र चिन्तितमस्ति। यथा अत्र आस्तीर्णम् इत्यत्र इर इत्यस्य प्राप्तिर्भवति। एवं निपूर्ताः इत्यत्र उर इत्यस्य प्राप्तिर्भवति। तत्र चरितार्थापि जायते। चक्रु इत्यत्र यणः प्राप्तिः भवति। अत्र जगुरुः इत्यत्र ग्री धातोः कि प्रत्यये अथवा किन् प्रत्यये एवमेव त्रिधातोः कि प्रत्यय अथवा किन् प्रत्यये अत्र आद्रिगमना इत्यनेन किकिनौ यदा भवति तदा अत्र बहुलं छन्दसि इति सूत्रेण अत्र उत्ते जगुरिः ततुः इति भवति। अत्र किरति गिरति इत्यादौ क्री घटकस्य इकारस्य अत्र इत्ते सति किरति इति रूपं जायते। अत्र किरति गिरति इति तुदादिगणस्य एतौ धातवौ स्तः धातवौ स्तः क्षम्यताम् अत्र धातु स्तः इति रूपं भवति। अस्माभिः तत्र शोभनः प्रयोगः न कृतः। धातुः धातु धातवः अत्र धातु भवतः इति वक्तव्यमसासीत्। अस्तु तावत् क्षम्यन्तु। तत्र अग्रे तावत् अत्र विचारः भवति। यतोहि अत्र किरति गिरति इत्यत्र यः अत्र इकारः किरति इत्यत्र यः इकारः भवति अत्र इत्ते सति तत्र कथं भवति अत्र तद्विषये अत्यपि चिन्तनीयः भवति। अत्र ऋकारस्य इत्त्वं जायते। तेन इत्त्वविधानेन एतत् सर्वं सिद्ध्यति। अत्र
तत्र यथा अत्र धातु भवति क्री इति ग्री इति। अत्र यह अत्र ग्री धातु यह वर्तते। तत्र एकं सूत्रम् अत्र भवति। अत्र ऋच्छत्रिताम् अत्र किं नामधेयम् अत्र ऋत इत् धातोः इति सूत्रेण अत्र इत्त्वं भवति। ऋत इत् धातोः इत्यनेन इत्त्वम् इत्त्वे सति अत्र पुनः तत्र किं न भवति रफरे सति किरति इति रूपं स्यात्। एवम् एतस्य स्वरूपम् अत्र प्रतिपादितम् आसीत्। पूर्वदिनेपि एतद्विषये चर्चा भवति स्म। अत्र एवं चेता गौः इत्यत्र गुणवृद्ध्योः स्थितिः वर्तते। अत्र चयनं चायकः इत्यत्र यणादेशस्य अथ च तत्र वृद्धेः गुणस्य च प्राप्तिर्भवति। अत्र यणादेशम् अत्र प्रबाध्य अत्र गुणः वृद्धिश्च भवतः एवं रूपेण अत्र तस्य विचारः पूर्वदिने कृतः तत्र सञ्जातः। एवमेव भलोपधातु प्रातिपदिक प्रत्यय समासान्तोदात्त निवृत्ति स्वरा एकादेशाश्च। भलो विषये गार्ग्यः वात्स्यः इति उदाहरणम्। एवं एकादेश यणादेशयोः अत्र दधीन्द्रः मधुकं दध्यत्र मध्वत्र इति दाक्षी दाक्षाणः अत्र उभयः तत्र प्राप्तिर्भवति। तो सर्वं प्रबाध्य अति भवसंज्ञायां जातं अत्र लोपे सति अत्र दाक्षी दाक्षाणः प्लाक्षी प्लाक्षाणः इति रूपं भवति। एवमेव दण्डाग्रं क्षुपाग्रम् इति दीर्घाकेतस्य अवकाशः। अथ च दाक्षी दाक्षाणः अत्र भलोपस्य अवकाशः। अत्र गंगा शब्दात् ढक प्रत्यय अण प्रत्यय च सति गंगा एय गंगा तत्र गांगा एय गांगा अ इत्यत्र उभयोः प्राप्तयोः सत्यात् सत्वात् तत्र भसंज्ञायां जातायाम् आकारस्य लोपे कृते सति गांगेयः गांगा इति भवति। एवं धातु स्वरः पचति पठति इत्यत्र एकादेश यणदेशो चक्रुतु इत्यादि। अत्र शिरार्थं श्रीषा इत्यत्र अत्र किं भवति यणादेशस्यापि प्राप्तिर्भवति। दीर्घश्रीषा इत्यत्र दीर्घस्य अप्राप्तिर्भवति। सर्वं प्रबाध्य पूर्वम् अत्र पूर्वपद प्रकृतिस्वरा भवति। अनन्तरम् अत्र यण कार्ये सति उदात्त स्वरितो स्वरितोनुदात्तस्य इति सूत्रेण अत्र यस्यर्थे इत्यस्य या घटकः आकारः उदात्तः स्वरितः भवति। पक्षे उदात्तश्च भवति। प्रातिपदिक स्वरस्य अवकाशः आम्रः शालः इति। यणादेशस्य अवकाशः पूर्वदर्शितः एव। अग्निउदकं वृक्षार्थम् अत्र उभयोः प्राप्तिर्भवति। अत्र अग्निशब्दः वस्तुतः अत्र यद्यपि अन्तोदात्तः भवितुमर्हति
किंतु अत्र एकं सूत्रं वर्तते इगन्तानाम् इति फिट् सूत्रेण अत्र द्यच् इगन्त अग्निशब्दः आद्युदात्तः भवति। फलतः अग्निघटकः इकारः अनुदात्तः भवति, किन्तु सः उदात्तादनुदात्तस्वरितः इति न स्वरितः भवति। एवं रूपेण सिद्ध्यते। किन्तु अत्र अग्निशब्दः यदा स्वतन्त्रः भवति समासात् प्राक्, तदा चेत् अत्र कार्यं स्यात् तर्हि अग्निशब्दः अनुदात्तः एव तिष्ठेत्। तस्य स्थाने चेत् पूर्वं यण् भवति तर्हि कार्यं न सिद्धेत् इति कृत्वा पूर्वं समासः, समासानन्तरम् अत्र पूर्वप्रकृतिस्वरः, तेन पूर्वप्रकृतिस्वरविधानेन सः स्वरितः भवति। तस्य स्थाने यण् सति अत्र यण् तत्र स्वरितः भवति। उदात्तस्वरितोर्या स्वरितोनुदात्तस्य इति तात्पर्यं तस्य जातम्। चिकीर्षु इत्यत्र उ प्रत्ययः प्रत्ययस्वरेण अत्र अयम् अन्तोदात्तः भवति। औगवः अयमपि अन्तोदात्तः। एवं यणः विषयः स एव अत्र चिकीर्षु अर्थम् औपगवार्थम् इति अत्र समासः। एकं सूत्रं वर्तते अर्थे, यत्र तत्पुरुष समासः अर्थ इत्यनेन भवति तत्र पूर्वप्रकृतिस्वरविधानं जायते। अतः पूर्वप्रकृतिस्वरविधानेन अत्र चिकीर्षु घटकस्य उकारस्य उदात्तस्य स्थाने यदा यण् भवति तदा चिकीर्ष्वार्थम् औपगवार्थम् इति रूपं जायते। समासान्तोदात्तस्य उदाहरणं राजपुरुषः ब्राह्मणकम्बलः, अत्र समासस्य सूत्रेण अन्तोदात्तः भवति। राजवैद्यर्थं राजवैदी ईहते यत्रापि तथैव अत्र पूर्वप्रकृतस्वरः चेत् पूर्वं न भवेत्, यण् स्यात् तर्हि अत्र उदात्तस्थानिकः यण् न भवेत् इति कृत्वा अत्र पूर्वं भवति पूर्वप्रकृतस्वरः, अनन्तरम् अत्र तत्र यण् भवति। तेन उदात्तस्वरितो स्वरितो उदात्तस्य सूत्रेण अत्र द्याघटकः अकारः तत्र स्वरितः भवति। राजवैदी हिते इत्यत्रापि तथैव राजवैदी ईहते में अत्र वैदी शब्दः उदात्तः भवति। ईयते इति घटकः ईकारः अत्र तिङ् सूत्रेण स्रवानुदात्तः भवति। किन्तु यदा अत्र कार्यं क्रियते एकादेशरूपः कार्यविशेषः, तदा अत्र तत्र स्वरितेवानुदात्ते पदावति सूत्रे वैकल्पिकः उदात्तः स्वरितश्च भवति। घटकः ईकारः। उदात्त निवृत्तिस्वरस्य अवकाशः नदी कुमारी इति कथितम् आसीत्। उदात्त निवृत्तिस्वरः इत्यस्य किं तात्पर्यं भवति? तत्र एकं सूत्रं वर्तते, अनुदात्तस्य च यत्रोदात्तलोपः। यस्मिन् अनुदात्ते परे यस्य उदात्तस्य लोपः भवति सः अनुदात्तः उदात्तः भवति। यथा तत्र नदी इति कुमारी इति, नदी इत्यत्र नद शब्दात् कुमारी इति कुमार शब्दात् तत्र ङि प्रत्ययः। द घटकः अकारः तत्र उदात्तः भवति। कुमार घटकः रकारः रकार आकारः अपि उदात्तः भवति। किन्तु यदा ङि प्रत्ययः क्रियते, ङि प्रत्ययस्य विधाने अत्र ङि प्रत्ययः अनुदात्तः वर्तते। अतः अत्र यदा अत्र ईकारे भवसंज्ञायां जातायां तत्र नद घटकस्य दकार घटकस्य अकारस्य कुमार इत्यत्र रकारेभ घटकस्य अकारस्य उदात्तस्य लोपः भवति। तस्मात् परः यः अनुदात्तः ई घटकः तत्र ङि इत्यस्य ङीप् इत्यस्य ईकारः सः उदात्तः भवति। एवं उदात्तनिवृत्तिस्वरस्य तात्पर्यं वर्तते। अत्रापि कुमार्यर्थं कुमारी ईहते इत्यापि तथैव। अदर कुमारी अर्थम इत्यत्र यदा ई घटकः ईकारः उदात्तः भवति तदा अत्र यणिसति। अत्र कुमार्यर्थम अत्र यः घटकः अकारः अत्र स्वरितः भवति। उदात्तस्वरितेन स्वरितो उदात्तस्य सूत्रेण कुमारी ईहते तत्र तिङ्गतः इत्यस्य निघातत्वात् ईहते इत्यस्य तत्र कुमारी घटकः यः ईकारः ईहते घटकः यः ईकारः उभयो यः एकादेशः स उदात्त स्वरिते वानुदात्ते पदवति सूत्रेण स्वरितः भवति। एवं रूपेण विचारः पूर्वदिने आसीत्। अद्य वार्तिकं वर्तते अल्लोपाल्लोपौ चार्थधातुके, अर्थात तत्र आर्धातुके परे ह्रस्वाकारस्य लोपः भवति, दीर्घाकारस्यापि लोपः भवति। तत्र एकादेशस्यापि प्राप्तिर्भवति। तत्र एकादेशम् अत्र परत्वात् प्रबाध्य
अल्लोपः आल्लोपः च भवता यथा अल्लोपस्य अवकाशः चिकीर्षिता जिहीर्षिता इत्यत्र अत्र सन्नन्तः चिकीर्षधातुः जिहीर्षधातुः तस्मात् त्रिच् प्रत्ययः अत्र इडागमोपहो तेन चिकीर्ष ईत्रि जिहीर्ष ईत्रि इत्यवस्थायाम् अत्र त्रिच इत्यस्य आर्धातुक संज्ञायां जातायाम् अतो लोपः इति सूत्रेण चिकीर्ष सा घटकस्य अकारस्य जिहीर्ष इत्यत्र षकार घटकस्य अकारस्य लोपे वर्ण सम्मेलने स्वादिकारे च सति चिकीर्षता जिहीर्षतः इति प्रयोगद्वयं सिद्ध्यति। एकादेशस्य अवकाशः अत्र वर्तते पचन्ति पठन्ति यत्र पच अन्ति पठ अन्ति अत्र अतो गुण इति सूत्रेण पररूपे सति पचन्ति पठन्ति इति भवति। अत्र चिकीर्षका जिहीर्षका अत्र उभयोः प्राप्तिर्भवति। अत्र एकादेशस्य प्राप्तिर्भवति अथ च अतो लोपः इत्यस्य प्राप्तिर्भवति। कथं चिकीर्ष इति सन्नन्तधातोः जिहीर्षति सन्नन्तधातोः अत्र णवुल् प्रत्ययः भवति। चिकीर्षति इति चिकीर्षका जिहीर्षति इति जिहीर्षका णवुल् इत्यत्र वु इत्यस्य स्थाने अक इति आदेशः तेन चिकीर्ष अक जिहीर्ष अक इति अर्धातुक संज्ञकः वर्तते। फलतः अत्र अतो लोपः इति लोपस्य प्राप्तिः वर्तते। एवमेव अतो गुण इति सूत्रेण अत्र पररूपस्य प्राप्तिर्वर्तते। कः भवेत् इत्यवस्थायाम् अत्र विप्रतिषेधे परमकार्यम् इति रीत्या अत्र लोपः प्रवर्तते परत्वात् तेन लोपे सति चिकीर्षका जिहीर्षा इति प्रयोगो सिद्ध्यतः। एवं दीर्घाकारस्य लोपस्यापि विषयः वर्तते पपिः ददिः अत्र पा धातोः अत्र की प्रत्यये सति अनुबन्धलोपे लिट्वद्भावात् अत्र द्वित्वादिकार्ये सति पपा ई इत्यवस्थायाम् आतो लोपीति च इति सूत्रेण आकारस्य लोपे वर्ण सम्मेलने पपिः एवमेव दधिः इति रूपौ इति प्रयोगौ सिद्ध्यतः। अत्र या प्रापणे धातुः वा प्रापणे धातुः लट् लकारे बहुवचने झि प्रत्यये तस्य झकारस्य अन्तादेशे या अन्ति वा अन्ति इत्यवस्थायाम् अत्र एकादेशस्य विधानं भवति। तेन अत्र दीर्घैकादेशः अर्थात् सवर्णदीर्घे यान्ति वान्ति इति प्रयोगो सिद्ध्यतः। अत्र ययतुः ययुः अत्र उभयोः प्राप्तिः वर्तते। कथमिति या प्रापणे धातुः वा गतिगन्धनयो धातुः अत्र लिट् लकारः तत्रापि बहुवचनं झीति प्रत्ययः ययुः इत्यत्र ययति इत्यत्र तस् प्रत्ययः तस् इत्यस्थाने तत्र अतुस् इति आदेशः झि स्थाने उस् इति आदेशः। या अतुस् या उस् इत्यवस्थायां द्वित्वादिकार्ये सति यया अतुस् यया उस् इति प्रयोगः भवति। अत्र एतस्मिन् स्थाने अत्र यया अतुस् इत्यत्र दीर्घस्य प्राप्तिः यया उस् इत्यत्र गुणस्य प्राप्तिः अथ च आतो लोप इति च इस सूत्रेण अत्र आकार लोपस्य प्राप्तिः कः भवेत् तो अत्र परत्वात् अत्र आकारस्य लोपे ययतुः ययुः इति प्रयोगो सिद्ध्यतः। एवमेव इयं उवं गुण वृद्धि टिन किन मित पूर्व पद विकाराश्च अर्थात अत्र इयं उवंग गुण वृद्धि टित कित मित पूर्व पद विकाराः एते कार्यविशेषाः एकादेश यणादेशाभ्याम भवन्ति विप्रतिषेधे अर्थात एकादेशौ प्रबाद्य पूर्व प्रतिषेधेन एते भवन्ति। एतेषां क्रमशः उदाहरणानि वर्तन्ते।
यथा इयं उंग इत्यस्य अत्र इयं इत्यत्र इयं उवंग इत्यस्य अवकाशः वर्तते श्रियौ श्रियः भ्रुवौ भ्रुवः। श्री इति शब्दः वर्तते एवमेव भ्रू इति शब्दः वर्तते। एतौ द्वावपि शब्दौ स्त्रीलिंगौ भवतः। अत्र श्री औ श्रीजस् एवमेव भ्रू औ भ्रूजस् इत्यवस्थायाम् अत्र किं भवति नेयङ्वङ्गस्थानावस्थी इति सूत्रेण अत्र इयङ्गादेशे सति श्रियौ श्रियः भ्रुवौ भ्रुवः इति प्रयोगो सिद्ध्यतः। एवमेव तत्र एकादेश यणयोः यत् कार्यं वर्तते तद्विषये पूर्वमपि एव निर्देशः कृतः आसीत्। तत्र यथा एकादेशस्य स्थानं वर्तते दधीन्द्रः मधुदकं, यणः स्वरूपं वर्तते दध्यत्र मध्वत्र इत्यत्र चरितार्थता वर्तते। अत्र किं भवति चिक्षयिव चिक्षयिम लुलुवतुः लुलुवुः कुपुवतुः कुपुवुः। अत्र उभयोः प्राप्तिः वर्तते अर्थात् तत्र इयं उङ् इत्यनयोः प्राप्तिः वर्तते। चिक्षयिव इत्यत्र इयङ् आदेशस्य, लुलुवुः इत्यत्र कुपवतुः इत्यत्र च उवङ् आदेशस्य प्राप्तिः वर्तते। अथ च यणः अपि प्राप्तिः वर्तते। कस्य विधानं स्यात्? तो अत्र चिक्षयिव इत्यत्र इयङ्, लुलुवतुः इत्य उवङ् अत्र भवति यणादेशं प्रवाद्य इति स्वरूपं वर्तते। अत्र अचेष्ण धातु भ्रुवां योर्वङ्गमौ इति सूत्रेण अत्र इयं वङ्गौ एतौ आदेशौ भवतः। एवं गुणवृद्ध्योः अवकाशः वर्तते चेताः गौः इत्यत्र। चेता इत्यत्र ची धातुः त्रिच् प्रत्ययः अत्र पुगन्त लघुधस्य नहीं सार्वधातुकारधातु इति सूत्रेण अत्र गुणः भवति। गौः इत्यत्रापि औत् भवति। एवमेव एकादेश यणादेशयोः तत्र उदाहरणं मधुदकं दध्यत्र मध्वत्र इत्यादि वर्तते एव, यस्य चर्चा पूर्वं कृता आसीत्। अत्र किं भवति साधुचायी सुचायी एवं तत्र शयिता शयितुम् अत्र उभयोः प्राप्तिर्भवति। कथमिति अत्र साधुचायी सुचायी इत्यत्र साधुपूर्वक ची चयने धातोः सुपूर्वक ची चयने धातोः अत्र णिनि प्रत्यये सति अत्र वृद्धिः प्राप्नोति। अथ च अत्र तत्र दीर्घः एकादेशः प्राप्नोति। सर्वं प्रबाध्य अत्र किं भवति वृद्धिर्भवति, तेन साधुचायी सुचायी इति भवति। एवं भावुकः इति भवति तत्र। एवं शयिता शयितुम् इति भवति। शयिता शयितुम् तत्र शी धातुः अत्र त्रिच् प्रत्ययः ईडागमः शी इति भवति। एवमेव तत्र शिङ् धातुः तुमुन् तत्रापि ईडागमः शी इ तुमुन् इति भवति। सर्वत्र दीर्घस्यापि प्राप्तिः वर्तते। एवमेव तत्र गुणः प्राप्तिः भवति। गुणः तत्र दीर्घं प्रबाध्य प्रवर्तते। एवं टितः अवकाशः षण्णां सप्तानां पञ्चानां। कथम अवकाशः वर्तते षण्णां सप्तानां पञ्चानां? अत्र एकं सूत्रं वर्तते षट् चतुर्थ्यश्च। अत्र षट् शब्दात् सप्तन शब्दात् पञ्चन शब्दात् षष्ठी बहुवचने आम् इति प्रत्यये सति अत्र षट् चतुर्भ्यश्च इत्यस्मात् सूत्रात् अत्र नुडागमः भवति। तेन अत्र टितः नुमः अत्र अवकाशः वर्तते। एवं एकादेशयणादेशयोः तत्र
पूर्वोक्ते एव उदाहरणे भवतः दधीन्द्रः मधूदकं दध्यत्र मध्वत्र इत्यादि रूपे रूपं सर्वम् उदाहरणं वर्तते। एव अत्र उभयोः प्राप्तिः भवति। वृक्षाणां वृक्षाणाम् अत्र वृक्ष आम् अत्र सुनद्यापो नुट् इति सूत्रेण नुटः प्राप्तिः वर्तते। अथ च आकाशसवर्णे दीर्घ इति सूत्रेण दीर्घस्य प्राप्तिर्वर्तते। दीर्घं प्रबाध्य परत्वात् अत्र नुडागमे दीर्घाधिकारे कृते सति वृक्षाणाम् इति रूपं भवति। एवं कितः अवकाशः साधुदायी सुहृदायी सुष्ठुदायी अत्र साधुपूर्वक दा धातुः एवं सुष्ठुपूर्वक दा धातुः। अत्र णिनि प्रत्ययः णिनि प्रत्यय कृते सति अत्र साधु दा इन सुष्ठु दा इन इत्यवस्थायाम् आतो युक् चण कृतोः इति सूत्रेण युडागमे सति साधुदायी सुष्ठुदायी इति प्रयोगो सिद्धता। अतः कितः उदाहरणं युक् इत्येवं किता उदाहरणम् अत्र साधुदायी सुष्ठुदायी इति भवति। एकादेशेणादेशयोः तत्र पूर्वं दर्शितम् एवं उदाहरणात् स्वरूपं वर्तते। दधीन्द्रा मोदकं दध्यत मध्वत इत्येवं रूपम्। अथ च दायकः धायकः दा धातुः धा धातुः अत्र अडौल् प्रत्ययः उकारस्य स्थाने भूकारस्य स्थाने अक् आदेशः। अत्र दा अक् धा अक् अत्र आतयुक्षण कृतो इत्यनेन युकः प्राप्तिः अपि वर्तते। अथ च सवर्णदीर्घस्यापि प्राप्तिः वर्तते। अत्र सवर्णदीर्घं प्रबाध्य अत्र युगागमे सति अत्र दायकः धायकः इति प्रयोगो सिद्ध्यता। एवं मित विषये अत्र प्रयोगः वर्तते। मितः अवकाशात् त्रिपुणी जतुनि इत्यत्र शब्दः जतु शब्दः नपुंसकलिङ्गः एतौ द्वौ शब्दौ। अस्मात् अत्र प्रथमा द्विवचने औ इति तस्य औ इति प्रत्ययस्य स्थाने अत्र शी इति आदेशः भवति नपुंसकाच्च इति सूत्रेण। तेन त्रपु ई जतु ई भवति। कोचित् नुम् विभक्त इति सूत्रेण नुमागमे णत्वे त्रिपुणि इत्यत्र णत्वे अत्र त्रपुनि जनुनि इति भवति इति पितः अवकाशः। एकादेशस्य पूर्वदर्शितः एव उदाहरण स्वरूपं वर्तते। अत्र अस्थीनि दधीनि अतिशखीनि अत्र किं भवति। अत्र नुमः अपि प्राप्तिः वर्तते। अथ च सवर्णदीर्घस्यापि प्राप्तिः वर्तते। यथा अस्ति इति शब्दः दधि इति शब्दः। प्रथमा बहुवचने जस् इति प्रत्ययः तस्य स्थाने जस्सो शी इति सूत्रेण अत्र शी इति आदेशः भवति। तत्र प्रत्ययत्व धर्ममादाय शकारस्य लोपे दधि इ अस्ति इ इत्यवस्थायाम् अत्र नुमा अचि नुम् विभक्त सूत्रेण नुमः प्राप्तिः वर्तते। अथ च आकाश सवर्णे दीर्घ इति सूत्रेण दीर्घस्य प्राप्तिः वर्तते। अत्र दीर्घं परत्वात् प्रबाध्य अत्र नुमागमे सति अस्थीनि दधीनि इत्यादि रूपाणि सिद्ध्यन्ति। एतानि रूपाणि कथं सिद्ध्यन्ति। परत्वात् प्रबाध्य एवं परत्वस्य महत्त्वं वर्तते। एवं पूर्वपद विकाराणाम् अवकाशः होतारो पोतारो अत्र होता च पोता च इति होता पोतारो एकं सूत्रं वर्तते आनङ् द्वन्द्वे। तो अत्र आनङ् द्वन्द्वे इति सूत्रेण अत्र द्वन्द्वसमासे अत्र पूर्वः यः होतृशब्दः तद्घटकः यः ऋकारः तस्स्थाने आनङ् इति आदेशे सति होता पोतारो इति भवति। एकादेशेणादेशयोः पूर्वदर्शितः एव उदाहरणविशेषः वर्तते। अत्र नेष्टोद्गातारौ आग्नेन्द्रम् अत्र उभयोः प्राप्तिर्वर्तते। कथं नेष्टा च उद्गाता च अत्र द्वन्द्वसमासः। अत्र नेष्टि उद्गाता इति स्थितिः वर्तते। अत्र किं भवति। अत्र यणः अपि प्राप्तिः वर्तते। अथ च
आनंग इति निर्देशस्य तत्र आनंग इति अत्र तत्र आदेशस्य प्राप्तिः भवति। तर्हि किं भवेत्? तत् पूर्वपद विकारः आनंग वर्तते, सः अत्र बलवान् भवति इति कृत्वा अत्र किं भवति? आनंग भवति, तेन नेष्टोद्घातारो इति भवति। एवं अत्र आग्नेन्द्रम इत्यत्रापि अत्र आग्नेन्द्रम इत्यत्रापि अग्नि इंद्रम इति वर्तते। तो अग्नि इंद्रम इत्यत्र किं भवति? अत्र तो एवं आग्नेन्द्रम इत्यत्रापि पूर्वकार्यस्य सत्त्वात् पूर्वकार्यं बलवत् भवति, तेन अत्र पूर्वं तत्र पूर्वसम्बन्धी कार्ये कृते सति अत्र आग्नेन्द्रम् इति सिद्ध्यते। अग्रे तावत् वार्तिकं भवति। अत्र उत्तरपदविकाराश्च उत्तरपदविकारविषयेपि चिन्तनं वर्तते। यथा अत्र उत्तरपदविकाराश्चेति वक्तव्यम्। उत्तरपदविकाराणाम् अवकाशः समीपं दुरीपम् इति। कथमिति उदाहरणं भवति अत्र। तो समीपम् इत्यत्र समाः आपाः यस्मिन् स्थले इति विग्रहे अत्र बहुव्रीहि समासः। जन्तुरूपसर्गेभ्योप ईत् इति सूत्रेण अपघटकस्य अकारस्य अत्र ईत्वे तत्र समीपम् इति भवति। एवं दुर्गताः आपः यस्मात् स्थानात् तत् दुरीपम् अत्रापि अपघटकस्य आकारस्य लोपे ईत्वे दुरीपम् इति भवति। एवम् अत्र चरितार्थः भवति द्व्यन्तरूपसर्गेभ्यो इति सूत्रेण अत्र ईत् विधान कार्य विशेषः। एवं एकादेश यणादेशयोः पूर्वदर्शितः एव उदाहरण विशेषः भवति। अत्र नीपं बीपं प्रेपं परेपम् इत्यत्र उभयोः प्राप्तिः भवति। अत्र निगताः आपः विगताः आपः प्रगताः आपः परगताः आपः इति विग्रहः अत्र वर्तते। समासः यदा भवति अत्र द्व्यन्तरूपसर्गे अपि इत्येन इकारस्य अपः घटकस्य अकारस्य अत्र ईत्वं भवति। तेन अत्र नि ईप वि ईप प्र ईप पर ईप इति अवस्था भवति। अत्र एकादेशस्य प्राप्तिर्भवति। अत्र नि अप एवं क्षमतां नि अप वि अप प्र अप पर अप इत्यवस्थायाम् अत्र द्व्यन्तरूपसर्गयो अपि इति सूत्रस्य प्राप्तिः वर्तते। नि अप अत्र यणादेशस्य वि अप इत्यत्रापि यणादेशस्य प्र अप इत्यत्र तत्र गुणरूपस्य एकादेशस्य पर अप अत्रापि तत्र प्र अप इत्यत्र पर अप इत्यत्र दीर्घरूपस्य एकादेशस्य प्राप्तिर्भवति। सर्वं प्रवाद्य अत्र परत्वात् प्रवाद्य अत्र किं भवति? अत्र अपघटकस्य अकारस्य ईत्वे सति अत्र नीपं दीपं प्रेपं परेपम् इत्यादि प्रयोगाः अत्र सिद्ध्यन्ते। एवम् एतस्य सूत्रस्य महद्व्याख्यानं वर्तते। अथ च कठिनमपि वर्तते। यतो स्वरप्रक्रियाविषयेपि अत्र विचारः वर्तते, समासप्रक्रियाविषयेपि विचारः वर्तते।
दिगन्तप्रक्रियाविषयेपि विचारः वर्तते तत्र एवं सर्वेपि विचाराः अत्र समागताः वर्तन्ते। इत्थं सम्यक्तया अत्र विचारः कृतः। अत्रैव विरम्यते। सर्वेभ्यो नमः। अथ च अद्य योगदिवसः। योगदिवसस्यापि सर्वेभ्यः मत्पक्षतः शुभकामनाः प्रदीयन्ते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।